Welcome to Champions Book of World Records. Officially do something great. The record of 360 Bharatanatyam Ashtavini Yogas with slokas and mudras in 6 minutes has been achieved by Shivaganga Ramchandran from Kannanur, Kerala, India as confirmed on 22nd of July, 2022. Congrats! विगजाब्जे पवित्तारि हरे आवत्ते कुचे
विरहे कुपुरे पूर्णचंद्रे सौंदर्यभावने दमिल्ले चंद्रशालाय ग्रामे च उद्धृतकोपयोः तटाके शकटे चक्रवाक्ये कलकलारवे श्लाघनेशोलपद्मश्च विद्यतौ वरतागमे कस्तूर्यां किञ्चिदर्थे स्वर्णे ताम्रे च लोहके आद्रे हीदे रसास्वदे लोचने वर्णवेदने प्रमाणे सारसे मन्दगमने शकलीकृते आनने कृततैलादो युज्यते चतुरःपरः भ्रमरे च शके शुके पक्षे सारसे कोकिलादिषु भ्रमराख्यश्च हस्तोऽयं कीर्तितो वरतागमे मङ्गल्यसूत्रबन्धे च उपदेशविनिश्चये रोमाचे मौक्तिकादौ च दीपवर्तिप्रसारणे निकषे मल्लिकादौ च चित्रे तल्लेखने तथा तंशे च जलबन्धे हंसास्यो युज्यते करः षट्सङ्ख्यायां सेतुबन्धे नखरेखाङ्कने तथा पितानां हंसपक्षोऽयं युज्यते करः उदरे बलिदाने च व्रणे कीटे महाभये अर्चने पञ्चसङ्ख्यायां सङ्गं शाख्यो नियुज्यते कुमुदे भोजने पञ्चबाणे मुद्रादिधारणे नाभौ च कदलीपुष्पे युज्यते मुकुलकरः कुक्कुटादौ बके काके पुष्ट्रे वत्से च लेखने युज्यते ताम्रचूडाख्यः करो वेदिभिः बिल्वपत्रे त्रित्वयुक्ते त्रिशूलकर ईडितः